लज्जापटावृते नित्यं सारदे ज्ञानदायिके पापेभ्यो नः सदा रक्ष कृपामयि नमोऽस्तु ते। कृष्णगत प्राणां तन्नाम श्रवण प्रियां तद्भावरंजिताकारां प्रणमामि मुहुर्मुहुः पवित्रं चरितं यस्य पवित्रं जीवनं तथा पवित्रता स्वरूपिन्यै तस्यै देव्यै नमो नमः।
प्रसन्ना प्रणतार्तिहन्त्री योगेन्द्र पूज्या युगधर्म पात्री देवीं प्रसन्ना प्रणतार्तिहन्त्री योगेन्द्र पूज्या युगधर्म पात्री तां शारदां भक्ति विज्ञानदात्रे तां शारदां भक्ति विज्ञानदात्रे दया स्वरूपा प्रणवामि नित्यं स्नेहेन बध्नासि मनोस्मदीया दोषान् शेषान् सगुणीकरोषि अहेतुनानो दयसे सदोषान् अहेतुनानो दयसे सदोषान् स्वां ये गृहीत्वा यदिदं विचित्रम् प्रसीद मातर विनयेन याचे नित्यं भव स्नेह भवति सुतेषु प्रेमैकबिन्दु चिरगर्धचित्ते प्रेमैकबिन्दु चिरगर्धचित्ते विषिञ्चचित्तं कुरुला सुशान्तं प्रेमैकबिन्दु चिरदग्धचित्ते विषिञ्चचित्तं कुरुला सुशान्तं जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयो श्रुत्वा प्रणमामि मुहुः।